अथ 670तमः सर्गः। प्रवृत्ते सङ्कुले तस्मिन् घोरे वीरजनक्षये अङ्गदः कम्पनम् वीरमास सादरणोत्सुकः। आहूय सोऽङ्गदम् कोपात् ताडयामास वेगितः। गदया कम्पनः पूर्वम् स चचालभृशा हतः। ससंज्ञाम् प्राप्य तेजस्वी चिक्षेप शिखरम् गिरेः। अर्दितश्च प्रहारेण कम्पनः पतितो भुवि। ततस्तु कम्पनम् दृष्ट्वा शोणिताक्षो हतम् रणे। रथेनाभ्यपतत्क्षिप्रम् तत्राङ्गदमभीतवत्। सोऽङ्गदम् निशितैर्बाणैस्तदा विव्याधवेगितः। शरीरदारणैस्तीक्ष्णैः कालाग्निसमविग्रहैः। क्षुरक्षुरप्रहाराचैर्वत्सदन्तैः शिलीमुखैः। कर्निशल्यविपाठैश्च बहुभिर्निशितैः शरैः। अङ्गदः प्रतिविद्धाङ्गो बालिपुत्रः प्रतापवान्। धनुरुग्रम् रथम् बाणान् ममर्दतरसा बली। शोणिताक्षस्ततः क्षिप्रमसि चर्म समाददे। उत्पपात तदा क्रुद्धो वेगवानविचारयन्। तम् क्षिप्रतरमाप्लुत्य परामृश्याङ्गदो बली। करेण तस्य तम् खड्गम् समाच्छिद्य ननाद च। तस्याम् सफलके खड्गम् निजघान ततोऽङ्गदः। यज्ञोपवीतवच्चैनम् चिच्छेदकपि कुञ्जरः। तम् प्रगृह्य महाखड्गम् विनद्य च पुनः पुनः। बालिपुत्रोऽभिदुद्रावरणशीर्षे परानरीन्। प्रजङ्घसहितो वीरो यूपाक्षस्तु ततो बली। रथेनाभिययौ क्रुद्धो बालिपुत्रम् महाबलम्। आयसीम् तु गदाम् गृह्य सवीरः कनकाङ्गदः। शोणिताक्षः समाश्वस्य तमेवानुपपातः। प्रजङ्घस्तु महावीरो यूपाक्षसहितो बली। गदयाभिययौ क्रुद्धो बालिपुत्रम् महाबलम्। तयोर्मध्ये कपिः श्रेष्ठः शोणिताक्षप्रजङ्घयोः। विशाखयोर्मध्यगतः पूर्णचन्द्र इवा बभौ। अङ्गदम् परिरक्षन्तौ मैन्दो द्विविद एव च। तस्य तस्थतुरभ्यासे परस्परदिदृक्षया। अभिपेतुर्महाकायाः प्रतियत्ता महाबलाः। राक्षसा वानरान् रोषादसि बाणगदाधराः। त्रयाणाम् वानरेन्द्राणाम् त्रिभिराक्षसपुङ्गवैः। संसक्तानाम् महद्युद्धमभवद्रोमहर्षणम्। ते तु वृक्षान् समादाय सम्प्रचिक्षिपुराहवे। खड्गेण प्रतिचिक्षेपतान् प्रजङ्घो महाबलः। रथानश्वान् द्रुमान् शैलान् प्रतिचिक्षिपुराहवे। शरौघैः प्रतिचिच्छेदतान् यूपाक्षो महाबलः। सृष्टान् द्विविधमयीम् दाभ्याम् द्रुमानुत्पाट्य वीर्यवान्। बभञ्जगदया मध्ये शोणिताक्षः प्रतापवान्। उद्यम्य विपुलम् खड्गम् परमर्मविदारणम्। प्रजङ्घो बालिपुत्राय अभिदुद्राववेगितः। तमभ्याशगतम् दृष्ट्वा वानरेन्द्रो महाबलः। आजघानाश्वकर्णेन द्रुमेणातिबलस्तदा। बाहुम् चास्य सनिस्त्रिंशमाजघानसमुष्टिना। वालिपुत्रस्य घातेन सपपातक्षितावसिः। तम् दृष्ट्वा पतितम् भूमौ खड्गम् मुसलसन्निभम्। मुष्टिम् संवर्तयामास वज्रकल्पम् महाबलः। सललाटे महावीर्यमङ्गदम् वानरर्षभम्। आजघान महातेजाः समुहूर्तम् चचालः। ससंज्ञाम् प्राप्य तेजस्वी वालिपुत्रः प्रतापवान्। प्रजङ्घस्य शिरः कायात् पातयामास मुष्टिना। स यूपाक्षोऽश्रुपूर्णाक्षः पितृव्ये निहते रणे। अवरुह्य रथात् क्षिप्रम् क्षीणेषु खड्गमाददे। तमापतन्तम् सम्प्रेक्ष्य यूपाक्षम् द्विविदस्त्वरन्। आजघानोरसि क्रुद्धो जग्राह च बलाद्बली। गृहीतम् भ्रातरम् दृष्ट्वा शोणिताक्षो महाबलः। आजघान महातेजा वक्षसि द्विविदम् ततः। स ततोऽभिहतस्तेन चचाल च महाबलः। उद्यताम् च पुनस्तस्य जहार द्विविदो गदाम्।
एतस्मिन्नन्तरे मैन्दो द्विविधाभ्यासमागमत् यूपाक्षम् ताडयामास तलेनोरसि वीर्यवान् तौ शोणिताक्षयूपाक्षौ प्लवङ्गाभ्यान्तरस्विनौ चक्रतुः समरे तीव्रमाकर्षोत्पाटनम् भृशम् द्विविधः शोणिताक्षम् तु विदधारनखैर्मुखे निष्पिपेष स वीर्येण क्षिता वा विध्यवीर्यवान् यूपाक्षमपि सङ्क्रुद्धो मैन्दो वानरपुङ्गवः पीडयामास बाहुभ्याम् पपातसहतः क्षितौ हतप्रवीरा व्यथिता राक्षसेन्द्रचमूस्तथा जगामाभिमुखी सा तु कुम्भकर्णात्मजो यतः आपतन्तीम् च वेगेन कुम्भस्ताम् सान्त्वयच्चमूम् अथोत्कृष्टम् महावीर्यैर्लब्धलक्षैः प्लवङ्गमैः निपातितमहावीराम् दृष्ट्वा रक्षश्चमूम् तदा कुम्भः प्रचक्रे तेजस्वी रणे कर्मसु दुष्करम् स धनुर्धन्विनाम् श्रेष्ठः प्रगृह्य सुसमाहितः मुमोचाशीविषप्रख्यान् छरान् देहविदारणान् तस्य तच्छुशुभे भूयः सशरम् धनुरुत्तमम् विद्युदैरावतार्चिष्मद्वितीयेन्द्रधनुर्यथा आकर्णकृष्टमुक्तेन जघानद्विविदम् तदा तेन हाटकपुङ्खेन पत्रिणा पत्रवाससा सहसाभिहतस्तेन विप्रमुक्तपदस्फुरन् निपपादत्रिकूटाभो विह्वलन् प्लवगोत्तमः मैन्दस्तु भ्रातरम् तत्र भग्नम् दृष्ट्वा महाहवे अभिदुद्राववेगेन प्रगृह्य विपुलाम् शिलाम् ताम् शिलाम् प्रचिक्षेप राक्षसाय महाबलः बिभेदताम् शिलाम् कुम्भः प्रसन्नैः पञ्चभिः शरैः सन्धाय चान्यम् सुमुखम् शरमाशीविषोपमम् आजघान महातेजा वक्षसि द्विविदाग्रजम् स तु तेन प्रहारेण मैन्दो वानरयूथपः मर्मण्यभिहतस्तेन पपात भुवि मूर्च्छितः अङ्गदो मातुलौ दृष्ट्वा मथितौ तु महाबलौ अभिदुद्राववेगेन कुम्भमुद्यतकार्मुकम् तमापतन्तम् विव्याध कुम्भः पञ्चभिरायसैः त्रिभिश्चान्यैः शितैर्बाणैर्मातङ्गमिव तोमरैः सोऽङ्गदम् बहुभिर्बाणैः कुम्भो विव्याधवीर्यवान् अकुण्ठधारैर्निशितैस्तीक्ष्णैः कनकभूषणैः अङ्गदः प्रतिविद्धाङ्गो वालिपुत्रो न कम्पते शिलापादपवर्षाणि तस्य मूर्ध्निववर्षः स प्रचिच्छेदतान् सर्वान् बिभेद च पुनः शिलाः कुम्भकर्णात्मजः श्रीमान् वालिपुत्रसमीरितान् आपतन्तम् च सम्प्रेक्ष्य कुम्भो वानरयूथपम् भ्रुवौ विव्याधबाणाभ्यामुल्काभ्यामिव कुञ्जरम् तस्य सुस्रावरुधिरम् पिहिते चास्य लोचने अङ्गदः पाणिना नेत्रे पिधाय रुधिरोक्षिते सालमासन्नमेकेन परिजग्राहपाणिना सम्पीड्योरसि सस्कन्धम् करेणाभिनिवेश्य च किञ्चिदभ्यवनम्यैनमुन्ममाथ महारणे तमिन्द्रकेतुप्रतिमम् वृक्षम् मन्दरसन्निभम् समुत्सृजत वेगेन मिषताम् सर्वरक्षसाम् सचिच्छेदशितैर्बाणैः सप्तभिः कायभेदनैः अङ्गदो विव्यथे भीक्ष्णम् सपपातमुमोह च अङ्गदम् पतितम् दृष्ट्वा सीदम् तमिव सागरे दुरासदम् हरिश्रेष्ठा राघवायन्यवेदयन् रामस्तु व्यथितम् श्रुत्वा वालिपुत्रम् महाहवे व्यादिदेश हरिश्रेष्ठान् जाम्बवत्प्रमुखांस्ततः ते तु वानरशार्दूलाः श्रुत्वा रामस्य शासनम् अभिपेतुः सुसङ्क्रुद्धाः कुम्भमुद्यतकार्मुकम् ततो द्रुमशिलाहस्ताः कोपसंरक्तलोचनाः रिरक्षिषन्तोऽभ्यपतन्नङ्गदम् वानरर्षभाः जाम्बवांश्च सुषेणश्च वेगदर्शी च वानरः कुम्भकर्णात्मजम् वीरम् क्रुद्धाः समभिदुद्रुवुः समीक्ष्यापततस्तांस्तु वानरेन्द्रान् महाबलान् आववारशरौघेण नगेनेव जलाशयम्
तस्य बाणपथम् प्राप्य न शेकुरपि वीक्षितुम् वानरेन्द्रा महात्मानो वेलामिव महोदधिः तांस्तु दृष्ट्वा हरिगणाञ्छरवृष्टिभिरर्दितान् अङ्गदम् पृष्ठतः कृत्वा भ्रातृजम् प्लवगेश्वरः अभिदुद्राव सुग्रीवः कुम्भकर्णात्मजम् रणे शैलसानुचरम् नागम् वेगवानिव केसरी उत्पाट्य च महावृक्षानश्वकर्णादिकान् बहून् अन्यांश्च विविधान् वृक्षांश्चिक्षेप स महाकपिः तान् छादयन्तीमाकाशम् वृक्षवृष्टिम् दुरासदा कुम्भकर्णात्मजः श्रीमांश्चिच्छेदस्वशरैः शितैः अभिलक्ष्येण तीव्रेण कुम्भेन निशितैः शरैः आचितास्ते द्रुमारेजुर्यथा घोराः शतघ्नयः द्रुमवर्षम् तु तद्भिन्नम् दृष्ट्वा कुम्भेन वीर्यवान् वानराधिपतिः श्रीमान् महासत्त्वो न विव्यथे स विद्यमानः सहसा सहमानस्तु तान् शरान् कुम्भस्य धनुराक्षिप्य बभञ्जेन्द्रधनुः प्रभम् अवप्लुत्य ततः शीघ्रम् कृत्वा कर्मसु दुष्करम् अब्रवीत् कुपितः कुम्भम् भग्नशृङ्गमिव द्विपम् निकुम्भाग्रजवीर्यम् ते बाणवेगम् तदद्भुतम् सन्नतिश्च प्रभावश्च तव वा रावणस्य वा प्रह्लादबलिवृत्रघ्नकुबेरवरुणोपमा एकस्त्वमनुजातोऽसि पितरम् बलवत्तरम् त्वामेवैकम् महाबाहुम् शूलहस्तमरिन्दमम् त्रिदशानातिवर्तन्ते जितेन्द्रियमिवाधयः विक्रमस्व महाबुद्धे कर्माणि मम पश्य च वरदानात् पितृव्यस्ते सहते देवदानवान् कुम्भकर्णस्तु वीर्येण सहते च सुरासुरान् धनुषीन्द्रजितस्तुल्यः प्रतापे रावणस्य च त्वमद्य रक्षसाम् लोके श्रेष्ठोऽसि बलवीर्यतः महाविमर्दम् समरे मया सह तवाद्भुतम् अद्य भूतानि पश्यन्तु शक्रशम्बरयोरिव कृतमप्रतिमम् कर्म दर्शितम् चास्त्रकौशलम् पतिता हरिवीराश्च त्वयैते भीमविक्रमाः उपालम्भभयाच्चैव नासि वीरमया हतः कृतकर्म परिश्रान्तो विश्रान्तः पश्य मे बलम् तेन सुग्रीववाक्येन सावमानेन मानितः अग्नेराज्यहुतस्येव तेजस्तस्याभ्यवर्धत ततः कुम्भस्तु सुग्रीवम् बाहुभ्याम् जगृहे तदा गजाविवातीतमदौ निःश्वसन्तौ मुहुर्मुहुः अन्योन्यगात्रग्रथितौ घर्षन्तावितरेतरम् सधूमाम् मुखतो ज्वालाम् विसृजन्तौ परिश्रमात् तयोः पादाभिघाताच्च निमग्ना चाभवन्मही व्याघूर्निततरङ्गश्च चुक्षुभे वरुणालयः ततः कुम्भम् समुत्क्षिप्य सुग्रीवो लवणाम्भसि पातयामास वेगेन दर्शयन्नुदधे स्थलम् ततः कुम्भनिपातेन जलराशिः समुत्थितः विन्ध्यमन्दरसङ्काशो विससर्पसमन्ततः ततः कुम्भः समुत्पत्य सुग्रीवमभिपात्य च आजघानोरसि क्रुद्धो वज्रकल्पेन मुष्टिना तस्य वर्म च पुस्फोटसञ्जज्ञे चापि शोणितम् तस्य मुष्टिर्महावेगः प्रतिजघ्ने स्थिमण्डले तस्य वेगेन तत्रासीत् तेजः प्रज्वलितम् महत् वज्रनिष्पेषसञ्जाता ज्वाला मेरोर्यथा गिरेः स तत्राभिहतस्तेन सुग्रीवो वानरर्षभः मुष्टिम् संवर्तयामास वज्रकल्पम् महाबलः अर्चिः सहस्रविकचरविमण्डलवर्चसम् समुष्टिम् पातयामास कुम्भस्योरसि वीर्यवान् स तु तेन प्रहारेण विह्वलो भृशपीडितः निपपात तदा कुम्भो गतार्चिरिव पावकः मुष्टिनाभिहतस्तेन निपपाताशुराक्षसः लोहिताङ्ग इवाकाशाद्दीप्तरश्मिर्यदृच्छया कुम्भस्य पततो रूपम् भग्नस्योरसि मुष्टिना बभौ रुद्राभिपन्नस्य यथा रूपम् गवाम् पतेः तस्मिन्हते भीमपराक्रमेण प्लवङ्गमाना वृषभेन युद्धे
महीसशैला सवना चचालभयम् च रक्षांस्यधिकम् विवेश। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 68तमः सर्गः।